अथ वैराग्यशतकं तृष्णादूषणम् चूडोत्तंसितचारुचन्द्रकलिका चञ्चच्छिखा भासुरो लीलादग्धविलोलकामशलभः श्रेयो दशाग्रे स्फुरन् अन्तःस्फूर्यदपारमोहतिमिर प्राग्भारमुच्छेदयन् श्चेतः सद्मनियोगिनां विजयते ज्ञानः प्रदीपो हरः। भ्रान्तं देशमनेकदुर्गविषमं प्राप्तं न किञ्चित् फलं त्यक्त्वा जातिकुलाभिमानमुचितं सेवा कृता निष्फला। भुक्तं मानविवर्जितं परगृहे श्वाशङ्कया काकवत्तृष्णे जृम्भसि पापकर्मपिशुने नाद्यापि सन्तुष्यसि। उत्खातं निधिशङ्कया क्षितितलं द्माता गिरेर्धावतो निस्तीर्णः सरिताम्बतिर्नृपतयो यत्नेन सन्तोषिताः। मन्त्राराधनतत्परेण मनसा नीताः श्मशाने निशाः प्राप्तः कर्णवराटकोऽपि न मया तृष्णे सकामा भवो। खलालापाः सोढाः कथमपि तदाराधनपरैर्निगृह्यान्तर्बाष्पं हसितमपि शून्येन मनसा कृतो वृत्तस्तम्भः प्रतिहतधियामञ्जलिरपि त्वमाशे मोघाशे किमपरमतो नर्तयसि माम्। अमीशां प्राणानां तुलितविसिनीपत्रयपयसाम् अमीशां प्राणानां तुलितविसिनीपत्रपयसाम् कृते किं नास्माभिर्विगलितविवेकैर्व्यवसितम्। यदाढ्यानामग्रे द्रविणमदनिस्संयमनसां कृतं म्लानव्रीडैर्निजगुणकथापातकमपि क्षान्तं न क्षमया गृहोचितसुखं त्यक्तं न सन्तोषतः सोढादुस्सह शीतवाततपन क्लेशानतप्तं तपः। ध्यातं वित्तमहर्निशं नियमितप्राणैर्न शम्भोपदम् तत्तत्कर्म कृतं यदेव मुनिभिः स्तैः फलैर्वञ्चिताः। भोगान् भुक्ता वयमेव भुक्ता स्तपो न तप्तं वयमेव तप्ताः कालो न यातो वयमेव याताः तृष्णा न जीर्णा वयमेव जीर्णाः। बलिभिर्मुखमाक्रान्तं फलितैरङ्कितं शिरः गात्राणि शिथिलायन्ते तृष्णैका तरुणायते। निवृत्ता भोगेच्छा पुरुष बहुमानोऽपि गलितः
समानाः स्वर्याताः सपदि सुहृदो जीवितसमाः शनैर्यष्ट्युत्थानौ घनतिमिररुद्धे च नयने अहो दुष्टः कायस्तदपि मरणापाय चकितः आशा नाम नदी मनोरथ जला तृष्णातरङ्गाकुला रागग्राहवती वितर्गविहगा धैर्यद्रुमध्वंसिनी मोहावर्तसुदुस्तरातिगहना प्रोत्तुङ्गचिन्तादडी तस्याः पारगता विशुद्धमनसो नन्दन्ति योगीश्वराः आशा नाम मनुष्याणां काचिदाश्चर्यशृङ्खला यया बद्धाः प्रधावन्ति मुक्तास्तिष्ठन्ति कुत्रचित् विषय परित्याग विडम्बनम् न संसारोत्पन्नं चरितमनुपश्यामि कुशलम् विपाकः पुण्यानां जनयति भयं मे विमृशतः महद्भिः पुण्यौघैः चिरपरिगृहीताश्च विषया महान्तो जायन्ते व्यसनमिव दातुं विषयिणाम् अवश्यं यादारश्चिरतरमुषित्वापि विषया वियोगे को भेदस्त्यजति न जनो यत्स्वयममून् भ्रयन्तः स्वातन्त्र्यादतुलपरितापाय मनसा स्वयं त्यक्ता ह्येते शमसुखमनन्तं विदधति ब्रह्मज्ञानविवेकनिर्मलधियः कुर्वन्त्यहो दुष्करम् यन्मुञ्चन्त्युपभोगभाञ्ज्यपि घना त्येकान्ततो निःस्पृहा ब्रह्मज्ञानविवेकनिर्मलधियः कुर्वन्त्यहो दुष्करम् यन्मुञ्चन्त्युपभोगभाञ्ज्यपि धना न्येकान्ततो निःस्पृहा सम्प्राप्तान्न पुरा न सम्प्रति न च प्राप्तौ दृढप्रत्ययान् वाञ्छामात्रपरिग्रहानपि परित्यक्तुं न शक्ता वयम् धन्यानां गिरिकन्धरेषु वसतां ज्योतिः परं ध्यायता आनन्दाश्रुकणान् पिबन्ति शकुना निःशङ्कमङ्केशयाः अस्माकं तु मनोरथोपरचितः प्रासादवापीतटा क्रीडाकाननकेलिकौतुकजुषा मायुः परं क्षीयते भिक्षाशनं तदपि नीरसमेकवारं शय्या च भूः परिजनो निजदेहमात्रम् वस्त्रं च जीर्णशतखण्डमयी च कन्धा हा हा तथापि विषया न परित्यजन्ति स्तनौ मांसग्रन्थि कनककलशाभित्युपमितौ मुखं श्लेष्माकारं तदपि च शशाङ्केन तुलितम् श्रवन्मूत्रक्लिन्नौ
करिवरशिरस्पर्धि जघनं मुहुर्निन्द्यं रूपं कविजनविशेषैर्गुरुकृतम् एको रागिषु च राजते प्रियतमा देहार्धहारी हरो एको रागिषु राजते प्रियतमा देहार्धहारी हरो नीरागेषु जनो विमुक्तललना संगो न यस्मात् परः दुर्वारस्मरबाणपन्नगविष व्यासंगमुग्धो जनः शेषः कामविडम्बितान्न विषयान् भोक्तुं न मोक्तुं क्षमः एको रागिषु राजते प्रियतमा देहार्धहारी हरो नीरागेषु जनो विमुक्तललना संगो न यस्मात् परः दुर्वारस्मरबाणपन्नगविषव्यासंगमुग्धो जनः शेषः कामविडम्बितान्न विषयान् भोक्तुं न मोक्तुं क्षमः अजानन्दाहात्म्यं पतदुशलभस्तीव्रदहने समीनोऽप्यज्ञानाद् बडिशयितुमश्नातु पिशुतम् बीजानन्दोऽप्येते वयमिह विपज्जालजटिलान्न मुञ्चामः कामा नः गहनो मोहमहिमा तृषा शुष्यत्यास्ये पिबति सलिलं शीतमधुरं क्षुधार्थः संशालिं कवलयति मांसादिकलितं प्रदीप्ते कामाग्नौ सुदृढतरमालिङ्गिति वधूं प्रतीकारं व्याधेः सुखमिति विपर्यस्यति जनाः तुंगं भीष्मसुताः सतामभिमताः संख्यातिगाः संपदः कल्याणी दयिता वयश्च नवमित्यज्ञान मूढो जनः मत्वा विश्वमनश्वरं निविशते संसारकारागृहे सन्दृश्य क्षणभङ्गुरं तदखिलं धन्यस्तु सन्न्यस्यते क्षीराणि किं पथि न सन्ति दिशन्ति भिक्षा नैवाङ्घ्रिपाः परभृतः सरितोऽप्यशुष्यन् रुद्धा गुहापि यमिनो धनिनोपपन्नान् कस्माद् भजन्ति कवयो धनदुर्मदान्धान् क्षीराणि किं पथि न सन्ति दिशन्ति भिक्षा नैवाङ्घ्रिपाः परभृतः सरितोऽप्यशुष्यन् रुद्धा गुहापि यमिनो धनिनोपपन्नान् कस्माद् भजन्ति कवयो धनदुर्मदान्धान् जीर्यन्ति जीर्यतः केशा दन्ता जीर्यन्ति जीर्यतः चक्षुश्रोत्रे च जीर्येते तृष्णैका तरुणायते दीनादीनमुखै स्वकीयशिशुकै राकृष्टजीर्णाम्बरा क्रोशद्भिः क्षुदितैर्निरन्नविधुरा दृश्या न चेद्गेहिनी
यांजाभङ्गभयेन गद्गदगलत्रुट्यद्विलीनाक्षरम् को देहीति वदेत् स्वदग्जठर स्यार्धे मनस्वी पुमान्। अभिमत महामानग्रन्थि प्रभेद पटीयसी गुरुतर गुणग्रामाम्भोजस्फुटोज्ज्वल चन्द्रिका विपुल विलस लज्जावल्लेवितान कुठारिका जठर पिठरी दुष्पूरेयं करोति विडम्बनाम्। पुण्ये ग्रामे बने वा महति सितपटच्छन्नपालीं कपाली मादायन्यायगर्भद्विजहुत हुतभुग् धूमधूम्रोपकण्ठे द्वारं द्वारं प्रविष्टो वरमुदरधरी पूरणाय क्षुधार्तो मानी प्राणी सनाथो न पुनरनुदिनं तुल्यकुल्येषु दीनः। गङ्गातरङ्गकणशीकरशीतलानि विद्याधराध्युषितचारुशिलातलानि स्थानानि किं हिमवतः प्रलयं गतानि यत्सावमानपरपिण्डरता मनुष्या। किं गन्धाः गन्धरेभ्यः प्रलयमुपगता निर्झरा वा गिरिभ्यः प्रध्वस्ता वा तरुभ्यः सरसफलभृतो बल्कलिन्यश्च शाखाः वीक्ष्यन्ते यन्मुखानि प्रसवमपगतः प्रश्रयाणां खलानां दुःखोपात्ताल्पवित्तस्मयपवनवशा नर्तितभ्रूलतानि। पुण्यैर्मूलफलैः प्रियप्रणयिनीं वृत्तिं कुरुष्वाधुना पुण्यैर्मूलफलैः प्रियप्रणयिनीं वृत्तिं कुरुष्वाधुना भूषय्यां नवपल्लवैरकृपणैरुत्तिष्ठयामो वनम्। क्षुद्राणामविवेकमूढमनसां यत्रेश्वराणां सदा वित्तव्याधिविकारविह्वलगिरां नामापि न श्रूयते। फलं स्वेच्छालभ्यं प्रतिवनमखेदं क्षितिरुहां पयः स्थाने स्थाने शिशिरमधुरं पुण्यसरिताम् मृदुस्पर्शाशय्या सुललितलता पल्लवमयी सहन्ते सन्तापं तदपि धनिनां द्वारि कृपणाः। फलं स्वेच्छालभ्यं प्रतिवनमखेदं क्षितिरुहां पयः स्थाने स्थाने शिशिरमधुरं पुण्यसरिताम् मृदुस्पर्शाशय्या सुललितलता पल्लवमयी सहन्ते सन्तापं तदपि धनिनां द्वारि कृपणाः। ते ये वर्धन्ते धनपतिपुरः प्रार्थना दुःखभाजो ये चाल्पत्वं ददति विषयाक्षेपपर्यस्तबुद्धेः तेषामन्तःस्फुरितहसितं वासराणां स्मरेयं ध्यानच्छेदे शिखरिकुहर ग्रावशय्या निषण्णः।
येषां दोषनिरन्तरप्रमुदितास्तेषां न भिक्षा तेषां न भिन्ना मुदो येषां दोषनिरन्तरप्रमुदितास्तेषां न भिन्ना मुदो ये त्वन्ये धनलुब्ध संकुलितधि ये त्वन्ये धनलुब्ध संकुलधियस्तेषां न तृष्णा हता। इत्थं कस्य कृते कृतः सविधिना तादृक्पदं सम्पदां स्वात्मन्येव समाप्त हेम महिमा मेरुर्न मे रोचते। ये सन्दोषनिरन्तरप्रमुदितास्तेषां न भिन्ना मुदो ये त्वन्ये धनलुब्धसङ्कुलधियः स्तेषां न तृष्णा हता। इत्थं कस्य कृते कृतः सविधिना तादृक्पदं सम्पदां स्वात्मन्येव समाप्त हेम महिमा मेरुर्न मे रोचते। वीक्षाहारमदैन्यमप्रतिसुखम् भीतिच्छिदं सर्वदा दुर्मात्सर्यमदाभिमानमथनं दुःखौघविध्वंसनम् सर्वत्रान्वहमप्रयत्नसुलभं साधुप्रियं पावनं शम्भोः सत्रमवार्यमक्षयनिधिं संशन्ति योगीश्वराः। भोगास्थैर्यं भोगानाम् अस्थैर्यम् भोगे रोगभयं कुले च्युतिभयं वित्ते नृपालाद्भयं माने दैन्यभयं बले रिपुभयं रूपे जराया भयं शास्त्रे वादिभयं गुणे खलभयं काये कृतान्ताद्भयं सर्वं वस्तु भयान्वितं भुवि नृणां वैराग्यमेवाभयम्। भोगे रोगभयं कुले च्युतिभयं वित्ते नृपालाद्भयं माने दैन्यभयं बले रिपुभयं रूपे जराया भयं शास्त्रे वादिभयं गुणे खलभयं काये कृतान्ताद्भयं सर्वं वस्तु भयान्वितं भुवि नृणां वैराग्यमेवाभयम्। आक्रान्तं मरणेन जन्मजरसा चात्युज्ज्वलं यौवनं सन्तोषो धनलिप्सया समसुखं प्रौढाङ्गना बिभ्रमैः लोकैर्मत्सरिभिः गुणा वनभुवो ब्यालैर्नृपा दुर्जनैरस्थैर्येण विभूतयोऽप्युपहता ग्रस्तं न किं केन वा। आक्रान्तं मरणेन जन्म जरसा चात्युज्ज्वलं यौवनं सन्तोषो धनलिप्सया समसुखं प्रौढाङ्गना बिभ्रमैः लोकैर्मत्सरिभिर्गुणा वनभुवो ब्यालैर्नृपा दुर्जनैरस्थैर्येण विभूतयोऽप्युपहता ग्रस्तं न किं केन वा। आदिव्याधिशतैर्जनस्य विविधैरारोग्यमुन्मूल्यते लक्ष्मीर्यत्र पतन्ति तत्र विवृतद्वारा इव व्यापदः जातं जातमवश्यमाशु विवशं मृत्युः करोत्यात्मसात् तत्किं तेन निरङ्कुशेन विधिना यन्निर्मितं
सुस्थिरम् भोगास्तुङ्गतरङ्गभङ्गतरलाः प्राणाः क्षणध्वंसिनः स्तोकान्येव दिनानि यौवनसुखस्फूर्तिः प्रिया सुस्थिता तत्संसारमसारमेव निखिलं बुद्ध्वा बुधा बोधका लोकानुग्रहपेशलेन मनसा यत्नः समाधीयताम् आयुर्वायुविघट्टिताभ्रपटलीलीनाम्बुबद्भङ्गुरं भोगामेघवितानमध्य विलसत्सौदामिनी चञ्चला लोला यौवनलालसास्तनुभृता मिथ्याकलय्यद्रुतम् योगे धैर्यसमाधिसिद्धिसुलभे बुद्धिं विदध्वं बुधाः आयुः कल्लोललोलं कतिपयदिवसस्थायिनी यौवनश्रीरर्थाः सङ्कल्पकल्पा घनसमयतडिद्बिभ्रमा भोगपूगाः कण्ठाश्लेषोपगूढं तदपि च न चिरं यत्प्रियाभिः प्रणीतम् ब्रह्मण्यासक्तचित्ता भवत भवभयाम्भोधिपारं तरीतुम् कृच्छ्रेणामेध्यमध्ये नियमिततनुभिः स्थीयते गर्भवासे कान्ताविश्लेषदुःखव्यतिकरविषमो यौवने चोपभोगः वामाक्षीणामवज्ञाभिहसितवसतिर्वृद्धभावोऽप्यसाधुः संसारे रे मनुष्या वदत यदि सुखं स्वल्पमप्यस्ति किञ्चित् व्याघ्रीव तिष्ठति जरा परितर्जयन्ति रोगाश्च शत्रव इव प्रहरन्ति देहम् आयुः परिश्रवति भिन्नघटादिवाम्भो लोकस्तदाप्यहितचा माचरतीति चित्रम् व्याघ्रीव तिष्ठति जरा परिदर्जयन्ति रोगाश्च शत्रव इव प्रहरन्ति देहम् आयुः परिश्रवति भिन्नघटादिवाम्भो लोकस्तथाप्यहित माचरतीति चित्रम् भोगाभङ्गुरवृत्तयो बहुविधास्तैरेव चायं भवः तत्कस्येह कृते परिभ्रमतरे लोकाः कृतं चेष्टितैः आशापाशशतोपशान्तिविशदं चेतः समाधीयताम् कामोत्पत्तिवशे स्वधामनि यद् श्रद्धेयमस्मद्वचः ब्रह्मेन्द्रादिमरुद्गणांस्तृणगणान्यत्र स्थितो मन्यते यत्स्वादाद्विरसा भवन्ति विभवा स्त्रैलोक्यराज्यादयः भोगः कोऽपि स एक एव परमो नित्योदितो जृम्भते भो साधो क्षणभङ्गुरे तदितरे भोगे रतिं मा कृथाः। काल महिमा। सारम्या नगरी महांस नृपतिः सामन्तचक्रं च तत् पार्श्वे तस्य च सा विदग्धपरिषत्ता चन्द्रबिम्बानना उद्वृत्तः स च राजपुत्रनिभः स्ते बन्दिनस्ताः कथाः सर्वं यस्य वशादगात् स्मृतिपथं कालाय तस्मै नमः।
यत्रानेकः क्वचिदपि गृहे यत्र तिष्ठत्यथैको यत्राप्येकस्तदनुभवस्तत्र नैकोऽपि चान्ते इत्थं नेयौ रजनिदिवसौ लोलयन् द्वाविवाक्षौ कालः कल्यो भुवनफलके क्रीडति प्राणिशारैः आदित्यस्य गतागतैरहरः संक्षीयते जीवितम् व्यापारैर्बहुकार्यभारगुरुभिः कालो न विज्ञायते दृष्ट्वा जन्मजरा विपत्तिमरणं त्रासश्च नोत्पद्यते पीत्वा मोहमयीं प्रमादमदिरा मुन्मत्तभूतं जगत् रात्रिः सैव पुनः स एव दिवसो मत्वा मुधा जन्तवो धावन्त्युद्यमिनस्तथैव निभृतः प्रारब्ध तत्तत्क्रियाः व्यापारैः पुनरुक्तभूतविषयैरित्थं विधेनामुना संसारेण कदर्थिता वयमहो मोहान्न लज्जामहे नद्यादं पदमीश्वरस्य विधिवत् संसारविच्छित्तये स्वर्गद्वारकपाटपाटनपटुर्धर्मोऽपि नोपार्जितः नारीपीनपयोधरोरुयुगलम् स्वप्नेऽपि नालिङ्गितम् मातुः केवलमेव यौवनवनच्छेदे कुठारा वयम् नाभ्यस्ता प्रतिवादिवृन्ददमनी विद्या विनीतोचिता खड्गाग्रैः करिकुम्भपीठदलनैर्नाकं न नीतं यशः कान्ता कोमलपल्लवाधररसः पीतो न चन्द्रोदये तारुण्यं गतमेव निष्फलमहो शून्यालये दीपवत् विद्यानाधिगता कलङ्करहिता वित्तञ्च नोपार्जितं शुश्रूषापि समाहितेन मनसा पित्रोर्न सम्पादिता आलोलायतलोचना युवतयः स्वप्नेऽपि नालिङ्गिताः कालोऽयं परपिण्डलोलुपतया काकैरिव प्रेर्यते वयं येभ्यो जाताश्चिरपरिगता एव खलु ते समं यै संवृद्धाः स्मृतिविषयतां तेऽपि गमिताः इदानीमेते स्म प्रतिदिवसमासन्नपतना गतास्तुल्यावस्थां सिकतिल नदीतीरतरुभिः आयुर्वर्षशतं नृणां परिमितं रात्रौ तदर्धं गतं तस्यार्धस्य परस्य चार्धमपरं बालत्ववृद्धत्वयोः शेषं व्याधिवियोगदुःखसहितं सेवादिभिर्नीयते जीवे वारितरङ्गचञ्चलतरे सौख्यं कुतः प्राणिनाम् क्षणं बालो भूत्वा क्षणमपि युवा कामरसिकः क्षणं वित्तैर्हीनः क्षणमपि च सम्पूर्णविभवः जराजीर्णैरङ्गैर्नट इव बलीमण्डिततनूर्नरः संसारान्ते विशति यमधानी यवनिकाम्
यति नृपति संवादः। त्वं राजा भयमप्युपासित गुरुः प्रज्ञाभिमानोन्नताः ख्यातस्त्वं विभवैर्यशांसि कवयो दिक्षु प्रतन्वन्ति नः। इत्थं मानधनातिदूरमुभयो रप्यावयोरन्तरम् यद्यस्मासु पराङ्मुखोऽसि भयमप्येकान्ततो निष्पृहाः। अर्थानामीशिषे त्वं भयमपि च गिरामीष्महे यावदर्थं शूरस्त्वं बाधिदर्भज्वरशमनविधा वक्षयं पाटवं नः। सेवन्ते त्वां धनान्धा मतिमलहतये मामपि श्रोतु कामा मय्यप्यास्थानते चेत्त्वयि मम नितरामेव राजन् गतोऽस्मि। भयमिह परितुष्टा बल्कलैस्त्वं दुकूलैः सम इह परितोषो निर्विशेषो विशेषः। स तु भवति दरिद्रो यस्य तृष्णा विशाला मनसि च परितुष्टे कोऽर्थवान् को दरिद्रः। भयमिह परितुष्टा बल्कलैस्त्वं दुकूलैः सम इह परितोषो निर्विशेषो विशेषः। स तु भवति दरिद्रो यस्य तृष्णा विशाला मनसि च परितुष्टे कोऽर्थवान् को दरिद्रः। फलमलमशनाय स्वादुपानाय तोयं शयनमवनिपृष्ठे वाससि वल्कले च। नवघनमधुपानभ्रान्त सर्वेन्द्रियाणामविनय मनुमन्तुं नोत्सहे दुर्जनानाम्। अशीमहि भयं भिक्षा माशावासो वसीमहि शयीमहि मही पृष्ठे कुर्वीमहि किमीश्वरैः। न नटा न विटा न गायका न च सभ्येतरबाधचुञ्चवः नृपमीक्षितुमत्र के वयं स्तनभारानमिता न योषितः। विपुलहृदयैर्धन्यैः कैश्चिज्जगज्जनितं पुरा विधितमपरैर्दत्तं चान्यैर्विजित्य तृणं यथा। इहै भुवनान्यन्ये धीराश्चतुर्दश भुञ्जते कतिपयपुरा स्वाम्ये पुंसां क एष मदज्वरः। अभुक्तायां यस्यां क्षणमपि न जातं नृपशतैर्भुवस्तस्या लाभे क इव बहुमानः क्षितिभृताम्। तदंशस्याप्यंशे तदभयबलेशोऽपि पतयो विषादे कर्तव्ये विदधति जडाः प्रत्युत मुदम्। अभुक्तायां यस्यां क्षणमपि न जातं नृपशतैर्भुवस्तस्या लाभे क इव बहुमानः क्षितिभृताम्। तदंशस्याप्यंशे तदभयबलेशोऽपि पतयो तदस्यंस्याप्यंशे तदभयबलेशेऽपि पतयो विषादे कर्तव्ये विदधति जडाः
प्रत्युतमुदम् अभुक्तायां यस्यां क्षणमपि न जातं नृपशतैर्भुवस्तस्या लाभे क इव बहुमानः क्षितिभृताम् तदंशस्याप्यंशे तदवयवलेशेऽपि पतयो विषादे कर्तव्ये विदधति जडाः प्रत्युतमुदम् मृत्पिण्डो जलरेखया बलयितः सर्वोऽप्ययं नन्वणुः स्वांशीकृत्य तमेव संयुगशतैराज्ञां गणा भुञ्जते ते दद्युर्ददतोऽथवा किमपरं क्षुद्रा दरिद्रा भृशम् धिक्तान् पुरुषाधवान् धनगणान् वाञ्छन्ति तेभ्योऽपि ये सजातः कोऽप्यासीन्मदनरिपुणा मूर्ध्नि धवलं कपालं यस्योच्चैर्विनिहितमलङ्कारविधये नृभिः प्राणत्राणप्रवणमतिभिः कैश्चिदधुना न मद्भिः कः पुंसा मयमतुल दर्पज्वरभरः मनः संबोधनम् मनः प्रति प्रतिबोधनम् परेषां चेतांसि प्रतिदिवसमाराध्य बहुधा प्रसादं किं नेतुं विशसि हृदयक्लेशकलिलम् प्रसन्ने त्वय्यन्तः स्वयमुदितचिन्तामणिगणो विविक्तः संकल्पः किमभिलषितं पुष्यति न ते परेषां चेतांसि प्रतिदिवसमाराध्य बहुधा प्रसादं किं नेतुं विशसि हृदयक्लेशकलिलम् प्रसन्ने त्वय्यन्तः स्वयमुदितचिन्तामणिगणो विविक्तः संकल्पः किमभिलषितं पुष्यति न ते परिभ्रमति किं मुदा क्वचन चित्तविश्राम्यता स्वयं भवति यद्यथा भवति तत्तथा नान्यथा अतीत मननुस्मरन्नपि च भाव्य संकल्पयन् तर्कित गमागमाननुभवामि भोगानहम् एतस्माद्भिरमेन्द्रियार्थगहना दायासगादाश्रय श्रेयो मार्गमनेकदुःखशमनव्यापारदक्षं क्षणात् स्वात्मी भावमुपैः सन्त्यज निजां कल्लोललोलां गतिं मा भूयो भज भङ्गुरां भवरतिं चेतः प्रसीदाधुना मोहं मार्जयतामुपार्जय रतिं चन्द्रार्धचूडामणौ चेतस्वर्गतरङ्गिणी तटभुवामासङ्गमङ्गीकुरु को वा बीजुषु बुद्बुदेषु च तडिल्लेखासु च श्रीषु च ज्वालाग्रेषु च पन्नगेषु च सरिद्वर्गेषु च प्रत्ययः चेतश्चिन्तयमारमां सकृद मामस्थायिनीमास्थया भूपालभ्रुकुटीकुटी विहरण व्यापारपण्याङ्गनाम् कन्था कञ्चुकिनः
प्रविश्य भवनद्वाराणि वाराणसी रथ्या पंक्तिषु पाणिपात्रपतितां भिक्षामपेक्षामहे। अग्रे गीतं सरसगवयः पार्श्वयोर्दाक्षिणात्याः पश्चाल्लीलाबलैर्णितं चामरग्राहिणीनाम् यद्यस्त्येवं कुरु भवरसास्वादने लम्पटत्वं नो चेच्चेतः प्रविश सहसा निर्विकल्पे समाधौ। प्राप्ताः श्रियः सकलकामदुघास्ततः किं न्यस्तं पदं शिरसि विद्विषतां ततः किं सम्पादिताः प्रणयिनो विभवैस्ततः किं कल्पस्थिता तनुभृतां स्तनवः ततः किम्। भक्तिर्भवे मरणजन्म भयं हृदि स्तम् स्नेहो न बन्धुषु न मन्मथजा विकाराः संसर्गदोषरहिता विजना बनान्ता वैराग्यमस्ति किमतः परमर्थनीयम्। तस्मादनन्तमजरं परमं विकासि तद्ब्रह्म चिन्तय किमे विरसद्विकल्पैः यस्यानुषङ्गिण इमे भुवनाधिपत्य भोगादयः कृपणलोकमताः भवन्ति। पातालमाविशति यासि नभो विलङ्घ्य दिङ्मण्डलं भ्रमसि मानसचापलेन भ्रान्त्यापि जातु विमलं कथमात्मलीनं न ब्रह्म संस्मरसि निर्वृतिमेषि येन। क्वचिद् रम्या रामा क्वचिदपि गलत्कुष्ठरुधिरा क्वचिद्वीणावाणी क्वचिदपि च हाहेतिरुदितं क्वचिद्विद्वद्गोष्ठी क्वचिदपि च हातानमतुलम्। न जाने संसारः किममृतमयः किं विषमयः। क्वचिद् रम्या रामा क्वचिदपि गलत्कुष्ठरुधिरा क्वचिद्वीणावाणी क्वचिदपि च हाहेतिरुदितं क्वचिद्विद्वद्गोष्ठी क्वचिदपि हतासानमतुलम्। न जाने संसारः किममृतमयः किं विषमयः। अहिरिव जनयोगं सर्वदा वर्जयेद्यः कुणमिव वसुनारीं त्यक्तकामो विरागी विषमिव विषयार्थान् मन्यमानो दुरन्तान् जयति परमहंसो मुक्तिभावं समेति। नित्यानित्यविचारः किं वेदैः स्मृतिभिः पुराणपठनैः शास्त्रैर्महाविस्तरैः स्वर्गग्रामकुटीनिवासफलदैः कर्मक्रियाविभ्रमैः मुक्त्वैकं भवदुःखभाररचना विध्वंसकालानलं स्वात्मानन्दपदप्रवेशकलनं शेषैर्वणिग्वृत्तिभिः।
यतो मेरुः श्रीमान् निपतति युगान्ताग्निदलितः समुद्राः शुष्यन्ति प्रचुरमकरग्राहनिलयाः धरा गच्छत्यन्तं धरणिधरपादैरपि धृता शरीरे का वार्ता करिकलभकर्णाग्रचपले गात्रं संकुचितं गतिर्विगलिता भ्रष्टा च दन्तावलिर्दृष्टिर्नश्यति वर्धते बधिरता वक्त्रं च लालायते वाक्यं नाद्रियते न बान्धवजनो भार्या न शुश्रूषते हा कष्टं पुरुषस्य जीर्णवयसः पुत्रोऽप्यमित्रायते वर्णं सितं झटिति वीक्ष्य शिरोरुहाणां स्थानं जरापरिभवस्य तदा पुमांसम् आरोपितास्ति सकलं परिहृत्य यान्ति चण्डालकूपमिव दूरतरं तरुण्यः यावत् स्वस्थमिदं शरीरमरुजं यावच्च दूरे जरा यावच्चेन्द्रियशक्तिरप्रतिहता यावत् क्षयो नायुषः आत्मश्रेयसि तावदेव विदुषा कार्यः प्रयत्नो महान् सन्दीप्ते भवने च कूपखननं प्रत्युद्यमः कीदृशः यावत् स्वस्थमिदं शरीरमरुजं यावज्जरा दूरतो यावच्चेन्द्रियशक्तिरप्रतिहता यावत् क्षयो नायुषः आत्मश्रेयसि तावदेव विदुषा कार्यः प्रयत्नो महान् सन्दीप्ते भवने च कूपखननं प्रत्युद्यमः कीदृशः तपस्यन्तः सन्तः किमधिनिवसामः सुरनदीं गुणोदारान्दारानुत परिचरामः सविनयं पिबामः शास्त्रौघानुत विविधकाव्यामृतरसान् न विद्मः किं कुर्मः कतिपयनिमेषायुषि जने दुराराध्याश्चामीतुरगच्चलचित्ताः क्षितिभुजो भयं च स्थूलेच्छाः सुमहति पदे बद्धमनसाः जरादेहं मृत्युर्हरति दयितं जीवितमिदं सखेनान्यच्छ्रेयो जगति विदुषोऽन्यत्र तपसः माने म्लायिनि खण्डिते च वसुनि व्यर्थे प्रयातेऽर्थिनि क्षीणे बन्धुजने गते परिजने नष्टे शनैर्यौवने युक्तं केवलमेतदेव सुधियां यज्जह्नुकन्यापयः पूतग्रावगिरीन्द्रकन्दरतटी कुञ्जे निवासः क्वचित् रम्याश्चन्द्रमरीचयस्तृणवती रम्या वनान्तस्थली रम्यं साधु समागमागमसुखं काव्येषु रम्याः कथाः कोपोपाहितबाष्पबिन्दुतरलं रम्यं प्रियाया मुखं सर्वं रम्यमनित्यतामुपगते चित्ते न किञ्चित् पुनः रम्यं हर्म्यतलं न किं वसदये श्राव्यं न गेयादिकं
किं वा प्राणसमागमसुखं नैवाधिकं प्रीतये किं तु भ्रान्तपतङ्गपक्षपवनव्यालोलदीपाङ्कुर छाया चञ्चलमाकलय्य सकलं सन्तो वनान्तं गताः यथा शृग्वीतूर्यैर्जनपरिवृतो वध्यपुरुषः प्रयन्वध्यस्थानं निपतति विषादे प्रतिपदम् तथा हे भोगस्था दिवस दिवसे मृत्युनिकटं व्रजन्तो मायूयं भवत विभवैर्दृप्तमनसः यथा शृग्वीतूर्यैर्जनपरिवृतो बध्यपुरुषः प्रयन्वध्यस्थानं निपतति विषादे प्रतिपदम् तथा हे भोगस्था दिवस दिवसे मृत्युनिकटं व्रजन्तो मायूयं भवत विभवैर्दृप्तमनसः। शिवार्चनम्। आसंसारं त्रिभुवनमिदं चिन्वतां ताततादृङ् नैवास्माकं नयनपदवीं श्रोत्रमार्गं गतो वा योऽयं दत्ते विषयकरिणी गाढगूढाभिमानः क्षीवस्यान्तःकरणकरिणः संयमालानलीला यदेतत् स्वच्छन्दं विहरणमकार्पण्यमशनं सहार्यैः संवासः श्रुतमुपशमैकव्रतफलं मनो मन्दस्पन्दं बहिरपि चिरस्यापि विमृशन् न जाने कस्यैषा परिणतिरुदारस्य तपसः यदेतत् स्वच्छन्दं विहरणमकार्पण्यमशनं सहार्यैः संवासः श्रुतमुपशमैकव्रतफलं मनो मन्दस्पन्दं बहिरपि चिरस्यापि विमृशन् न जाने कस्यैषा परिणतिरुदारस्य तपसः जीर्णा एव मनोरथाश्च हृदये यातं च तद्यौवनम् हन्ताङ्गेषु गुणाश्च बन्ध्यफलतां याता गुणज्ञैर्विना किं युक्तं सहसाभ्युपैति बलवान् कालः कृतान्तो क्षमी हा ज्ञातं मदनान्तकाङ्घ्रियुगलं मुक्त्वास्ति नान्या गतिः महेश्वरे वा जगतामधीश्वरे जनार्दने वा जगदान्तरात्मनि न वस्तुभेदः प्रतिपत्तिरस्ति मे तथापि भावः तरुणेन्दुशेखरे स्फुरत्स्फारज्योत्स्नाधवलिततले क्वापि पुलिने सुखासीनाः शान्तध्वनिषु रजनीषु द्युसरितः भवाभोगोद्विग्ना शिव शिव शिवेत्युच्चवचसः कदा यास्यामोऽन्तर्गतबहुलबाष्पाकुलदृशः
स्फुरत्स्फारज्योत्स्नाधवलितदले क्वापि पुलिने सुखासीनाः शान्तध्वनिषु रजनीषु द्युसरितः भवाभोगोद्विग्ना शिव शिव शिवेत्युच्चवचसः कदा यास्यामोऽन्तर्गत बहुलबाष्पाकुलदृशः स्फुरत्स्फारज्योत्स्नाधवलितदले क्वापि पुलिने सुखासीनाः शान्तध्वनिषु रजनीषु द्युसरितः भवाभोगोद्विग्नाः शिव शिव शिवेत्युच्चवचसः कदा यास्यामोऽन्तर्गत बहुलबाष्पाकुलदृशः विस्तीर्णे वितीर्णे सर्वस्वे तरुणकरुणापूर्णहृदयाः स्मरन्तः संसारे विगुणपरिणामां विधिगतिं कदा पुण्यारण्ये परिणतशरच्चन्द्रकिरणा स्त्रियामानेष्यामो हरचरणचिन्तैकशरणाः कदा वाराणस्यामरतटिनी रोदसी वसन् वसानः कौपीनं शिरसि निदधानोऽञ्जलिपुटम् अये गौरीनाथ त्रिपुरहरशम्भो त्रिनयन प्रसीदेत्याक्रोशन्निमिषमिव नेष्यामि दिवसान् स्नात्वा गाङ्गैः पयोभिः शुचिकुसुमफलैरर्चयित्वा विभो त्वां ध्येये ध्यानं निवेश्य क्षितिधरकुहरग्रावपर्यङ्कमूले आत्मा रामः फलाशी गुरुवचनरतः स्त्वत्प्रसादात् स्मरारे दुःखं मोक्ष्ये कदाहं समकरचरणे पुंसि सेवा समुत्थम् स्नात्वा गाङ्गैः पयोभिः शुचिकुसुमफलैरर्चयित्वा विभो त्वां ध्येये ध्यानं निवेश्य क्षितिधरकुहरग्रावपर्यङ्कमूले आत्मा रामः फलाशी गुरुवचनरतः स्त्वत्प्रसादात् स्मरारे दुःखं मोक्ष्ये कदाहं समकरचरणे पुंसि सेवा समुत्थम् एकाकी निष्पृहः शान्तः पाणिपात्रो दिगम्बरः कदा शम्भो भविष्यामि कर्मनिर्मूलनक्षमः पाणिं पात्रयतां निसर्गशुचिनाभैक्षेण सन्तुष्यताम् यत्र क्वापि निषीदतां बहुतृणं विश्वं मुहुः पश्यताम् अत्यागेऽपि तनोरखण्डपरमानन्दा बबोधस्पृशा मध्वा कोऽपि शिवप्रसादसुलभः सम्पत्स्यते योगिनाम् अहौ वा हारे वा बलवति वा सुहृदि वा मणौ वा लोष्ठे वा कुसुमशयने वा दृशदि वा तृणे वा स्त्रैणे वा मम समदृशो यान्तु दिवसाः
क्वचित् पुण्येरण्ये शिव शिव शिवेति प्रलपतः। अवधूतचर्या। कौपीनं शतखण्डजर्जरतरं कन्था पुनस्तादृशी नैश्चिन्त्यं निरपेक्षभैक्षमशनं निद्रा श्मशाने बने स्वातन्त्र्येण निरङ्कुशं विहरणं स्वान्तं प्रशान्तं सदा स्थैर्यं योगमहोत्सवेऽपि च यदि त्रैलोक्यराज्येन किम्। ब्रह्माण्डमण्डली मात्रं किं लोभाय मनस्विनः शफरी स्फुरितेनाब्धिः क्षुब्धो न खलु जायते। मातर्लक्ष्मी भजस्व कञ्चिदपरं मत्काङ्क्षिणीमास्म भू। मातर्लक्ष्मी भजस्व कञ्चिदपरं मत्काङ्क्षिणीमास्म भूर्भोगेषु स्पृहयालवस्तव वशे का निःस्पृहाणामसि। सद्यस्यूतपलाशपत्रपुटिका पात्रे पवित्रीकृतैर्भिक्षासक्तुभिरेव सम्प्रति वयं वृत्तिं समीहामहे। महिषय्या शय्या विपुलमुपधानं भुजलता वितानं चाकाशं व्यजनमनुकूलो यमनिलः स्फुरद्दीपश्चन्द्रो विरतिवनिता सङ्गमुदितः सुखं शान्तः शेते मुनिरतनुभूतिर्नृप इव। भिक्षाशी जनमध्यसङ्गरहितः स्वायत्तचेष्टः सदा हानादानविविक्तमार्गनिरतः कश्चित् तपस्वी स्थितः रत्याकीर्णविशीर्णजीर्णवसनः सम्प्राप्तकन्थासनो निर्मानो निरहङ्कृतिः शमसुखा भोगैकबद्धस्पृहा। चण्डालः किमयं द्विजातिरथवा शूद्रोऽथवा तापसः किं वा तत्त्वनिवेशपेशलमधिर्योगीश्वरः कोऽपि किम्। इत्युत्पन्नविकल्पजल्पमुखरैराभाष्यमाणा जनैर्न क्रुद्धा पथिनैव तुष्टमनसो यान्ति स्वयं योगिनः। हिंसाशून्यमयत्नलभ्यमशनं धात्रामरुत्कल्पितं व्यालानां पशवस्त्रिणाङ्गुरभुजः सृष्टाः स्थलेशायिनः संसारार्णवलङ्घनक्षमधियां वृत्तिः कृता सा नृणां यामन्वेषयतां प्रयान्ति सततं सर्वे समाप्तिं गुणाः। गङ्गातीरे हिमगिरिशिलाबद्धपद्मासनस्य ब्रह्मध्यानाभ्यसनविधिना योगनिद्रां गतस्य किं तैर्भाव्यं मम सुदिवसैर्येषु ते निर्विशङ्काः कण्डूयन्ते जरठहरिणा स्वाङ्गमङ्के मदीये। गङ्गातीरे हिमगिरिशिलाबद्धपद्मासनस्य ब्रह्मध्यानाभ्यसनविधिना योगनिद्रां गतस्य किं तैर्भाव्यं
मम सुदिवसैर्येषु ते निर्विशङ्काः कण्डूयन्ते जरठहरिणाः स्वाङ्गमङ्गे मदीये। पाणिः पात्रं पवित्रं भ्रमणपरिगतं वैक्षमक्षय्यमन्नं विस्तीर्णं वस्त्रमाशा दशकमपमलं तल्पमस्वल्पमुर्वी येषां निस्सङ्गताङ्गीकरणपरिणतः स्वान्तसन्तोषिणस्ते धन्याः सन्न्यस्तदैन्यव्यतिकरनिकराः कर्म निर्मूलयन्ते। मातर्मेदिनि तात मारुतसखे तेजः सुबन्धो जलभ्रातर्व्योम निबद्ध एष भवतामन्त्यः प्रणामाञ्जलिः। युष्मत्सङ्गवशोपजातसुकृतः स्फारस्फुरन्निर्मला ज्ञानापास्तसमस्तमोहमहिमा लीये परब्रह्मणि। मातर्मेदिनि तात मारुतसखे तेजः सुबन्धो जल भ्रातर्व्योम निबद्ध एष भवतामन्त्यः प्रणामाञ्जलिः। युष्मत्सङ्गवशोपजातसुकृतः स्फारस्फुरन्निर्मलः ज्ञानापास्तसमस्तमोहमहिमा लीये परब्रह्मणि। धैर्यं यस्य पिता क्षमा च जननी शान्तिः प्रिया गेहिनी सत्यं मित्रमिदं दया च भगिनी भ्राता मनः संयमः। शय्या भूमितलं दिशोऽपि वसनं ज्ञानामृतं भोजनं ये ते सन्ति कुटुम्बिनो मम सखे कस्माद्भयं योगिनः। धैर्यं यस्य पिता क्षमा च जननी शान्तिश्चिरं गेहिनी सत्यं मित्रमिदं दया च भगिनी भ्राता मनः संयमः। शय्या भूमितलं दिशो विवसनं ज्ञानामृतं भोजनं ये ते यस्य कुटुम्बिनो बदसखे कस्माद्भयं